ललिता सहस्रनाम स्तोत्रम् ध्यानम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुश पुष्पबाणचापाम् अणिमादिभिरामृतां मयूखैः अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्देम पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम् ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्त्सितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामे समानसा अनाकलितसादृश्य चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ता फलान्विता कामेश्वर प्रेम रत्नमणिप्रतिपण नमः। ओं हिमाचल महावंश पावनाय नमः। ओं शंकरारात्मक सौंदर्य शरीराय नमः। ओं लसन्मरक्त स्वच्छ विग्रहाय नमः। ओं माजित सौंदर्य लावण्याय नमः। ओं शेषांक शेखर प्राणवल्लभाय नमः। ओं सदा पंचदशात्मिक स्वरूपाय नमः। अरुणारुण कौसुम्भ वस्त्रभास्वत्कटितटी रत्नकिङ्किणिका रम्य रसनादामभूषिता कामेशज्ञ ग्रापयामि दीपं दर्शयामि गुरुसकलनैवेद्यं समर्पयामि। श्रीललिता शिवज्योति सर्वकामदा श्रीविलया विरामया सर्वमङ्गला श्रीललिता शिवज्योति सर्वकामदा जगमुల परिपालिంచే జననీ అనయమును కనికరమున కాపాడే జననీ పరిపాలించే జననీ అనయమును కనికరమున కాపాడే జననీ మనసే నీ వసమై స్మరణే
చక్కని తల్లికి సూర్య ఒకసారి తిప్పి అదే కదా